दृष्ट्वा शिक्षेरन् इति भारतीयानाम् अस्माकम् एका प्रसिद्धिः अस्ति। स्त्रीणां विषये, प्रकृतिविषये, परस्परचिन्तनविषये च भारतीयं चिन्तनम् अत्यन्तं विलक्षणम्। वयं कदापि दुष्टचिन्तनं न कृतवन्तः। ये दुष्टचिन्तनं कृतवन्तः तेषां विषयेपि अस्माकं शिक्षणमस्ति। उदाहरणार्थं वयं रामायणं जानीमः वा न वा? मध्ये मध्ये उत्तरं दातव्यं। जानीमः वा न वा? मध्ये मध्ये उत्तरं किमर्थं दातव्यम्? अल्पाहारः बहु सम्यक् आसीत्, तेन कारणेन मध्ये मध्ये एवं भवति। यदा वयम् उत्तरं दद्मः तदा सोऽपि जनः जागरूकः भवति। समाजहिताय उत्तरदानं। निद्रा कर्तुं शक्यते वा न वा? कर्तुं शक्यते। गोवर्धन महोदय यदि वदति अहं निद्रां कर्तुम् इच्छामि, स्वातन्त्र्यं, सर्वे निद्रां कुर्युः, कापि समस्या नास्ति, आक्षेपः नास्ति। किन्तु नियमद्वयं पालनीयं। प्रथमः नियमः न करणीयं, घोरिका न करणीया। यदि अहं घोरिकां करोमि अध्यक्ष महोदयस्य निद्राभङ्गः भवति, तत् पापम्। अध्यक्ष महोदय घोरिकां करोति, मम निद्राभङ्गः भवति, तदपि पापम्। अतः घोरिका न करणीया, प्रथमः नियमः। द्वितीयः नियमः, एकस्थाने स्थित्वा नाम उपविश्य शान्ततया निद्रा करणीया। एवं न करणीयं। किमर्थं? तस्य निद्राभङ्गः भवति। अतः पतनं विना, घोरिकां विना निद्रा कर्तुं शक्यते इति नियमः अस्ति। किन्तु प्रश्नानाम् उत्तरं तु अवश्यं दातव्यम्। अस्तु, तर्हि उत्तरं दद्मः। केचन सर्वदापि जागरूकाः एव भवेयुः। अस्तु, तर्हि अस्माकं चिन्तनं किं? पृथिव्यां सर्वमानवाः वयं सर्वदापि विलक्षणं चिन्तनं कृतवन्तः, इदानीमपि कुर्वन्तः स्मः। भारते इदानीम् एकं महापर्व चलति। किं पर्व तद्? महाकुम्भः। अस्माकम् आन्ध्रप्रदेशस्य संस्कृतकुम्भः अत्र प्रचलति, किन्तु प्रयागराजे महाकुम्भः प्रचलति। ये ये गतवन्तः ते तस्य सुखं जानन्ति। तत्र सर्वेषां दृष्टिः केवलं कुम्भस्नाने, अन्यत्र कुत्रापि दृष्टिः नास्ति। किमपि विचित्रं चिन्तनं नास्ति, किमपि दरिद्रचिन्तनं नास्ति। एकमेव चिन्तनं, मया सङ्गमे स्नानं करणीयम्। भवान् किं जातीयः, किं प्रदेशीयः, किं भाषीयः, महिला वा पुरुषो वा वृद्धो वा बालो वा, कोऽपि भेदः नास्ति। सर्वेपि गङ्गामातुः पुत्राः, सर्वेपि कुम्भस्य भक्ताः, सर्वेपि हिन्दवः, सर्वेपि भारतीयाः, सर्वेपि मम बान्धवाः इति एका एव भावः तत्र अस्ति। अहं गतसप्ताहे तत् पुण्यस्थानं दृष्ट्वा आगतवान्। महान् आनन्दः। यः कोऽपि यस्य कस्यापि साहाय्यं करोति, पूर्वपरिचयः नावश्यकः। तद् यदा चित्रं दृष्टं तदा मनसि आगतम्, आम्, एषः अस्ति भारतदेशः, यत्र कोऽपि भेदः नास्ति, यत्र सर्वेषां मनसि पवित्रभावना एव अस्ति, तस्य भारतदेशस्य अहं नागरिकः इति कारणेन मम बलम् अधिकं, मम भाग्यम् उज्ज्वलम् इति कारणेन यः कोऽपि जनः तत्र गच्छति सः धन्यतां प्राप्नोति। कष्टमस्ति, दूरं चलनीयं भवति, रात्रौ शैत्यमस्ति, दिने आतपः अस्ति, तत्र तत्र कदाचित् खाद्यं न प्राप्यते इति जनाः फेस्बुक् मध्ये स्थापयन्ति, किन्तु तस्य मूल्यमेव नास्ति। मूल्यं कस्य? सामूहिक कुम्भस्नानस्य। सा अस्माकं परम्परा। किन्तु अस्माकं परम्परायाम् अन्येकः श्लोकः अस्ति, बहु प्रसिद्धः। पुराणमित्येव न साधु सर्वम् इति वदन्ति। यद् पुराणे अस्ति तत् सर्वमेव योग्यं,
इति नास्ति। अस्माकं पूर्वजाः अपि तथैव उक्तवन्तः, यद् वयं वदामः तत् सर्वं सम्यक् इति न चिन्तयन्तु, परिशीलयन्तु, तस्य परीक्षां कुर्वन्तु, अनुभवं प्राप्नुवन्तु, अनन्तरं विश्वासं कुर्वन्तु। एतत् सर्वं पुराणेषु लिखितं, किन्तु इदानीं भारतदेशस्य स्थितिः वस्तुतः एतादृशी अस्ति वा? किञ्चित् चिन्तनं कुर्मः चेत् कदाचित् दुःखं भवति। वयं सर्वे वदामः भारतदेशः अथवा भारतदेशमपि त्यजामः, मानवाः वयं विकासं प्राप्तवन्तः स्मः। कं प्राप्तवन्तः स्मः? विकासं प्राप्तवन्तः। कीदृशः विकासः प्राप्तः? अहम् अत्र उपविश्य वदामि, सा तत्र उपविश्य शृणोति, एषः यन्त्रविकासः। अहम् अत्र वदामि, कोऽपि अमेरिकायां शृणोति, तन्त्रविकासः। यन्त्राणां विकासः जातः, तन्त्राणां विकासः जातः। UPI मध्ये अद्य जनाः बहुत्र दृश्यन्ते, भिक्षुकाः सन्ति, तेषां समीपेपि एकं QR कोड् अस्ति, प्लीज स्कैन एंड पे। किं पे? भिक्षा। भिक्षुकाणां समीपेपि QR कोड् अस्ति, इतोपि कः विकासः आवश्यकः इति जनाः वदन्ति। अमेरिका सदृशे देशे यः अत्यन्तं प्रगतदेशः इति वदन्ति, भवतां विश्वासः न भवेत्, तत्र QR कोड् नास्ति, UPI ट्रांजेक्शन नास्ति। यदि अहम् अत्र उपविश्य महोदयाय धनं प्रेषयितुम् इच्छामि, दिनत्रयम् आवश्यकं। कति दिनानि? कस्मिन् देशे? अमेरिका देशे। भारतदेशे सेकंड त्रयमपि न आवश्यकं। QR कोड स्कैन करोतु, महोदय धनं प्रेषयतु, प्रेषितम्। एषः विकासः अस्ति। किन्तु तादृशस्य विकासस्य पृष्ठभूमौ अस्माभिः बहवः अपराधाः अपि कृताः, बहवः दोषाः अपि कृताः। वयं सुन्दराणि यन्त्राणि आनीतवन्तः, किन्तु यन्त्रस्य कारणेन मानवानाम् अस्माकं च दूरं वर्धितवन्तः। कुत्रापि पश्यतु, अपवादः नास्ति। पुनः वदामि, सचिनः वदति इति कारणेन विश्वासः करणीयः नास्ति। अनुभवं प्राप्य विश्वासं कुर्वन्तु। रेलयाने, बस् याने, मन्दिरे, उद्याने, मार्गे पुरातनकाले जनाः परस्परं सम्भाषणं कुर्वन्ति स्म। इदानीं कोऽपि सम्भाषणं न करोति, सर्वे मोबाइल मध्ये रील्स पश्यन्तः भवन्ति। सत्यमस्ति वा नास्ति? उद्यानं गच्छन्ति, सुन्दराणि पुष्पाणि सन्ति, सुन्दराः वृक्षाः सन्ति, नदी अस्ति, पक्षिणः सन्ति, तन्न पश्यन्ति। किं पश्यन्ति? एषः विकासः अस्ति वा? महानगरेषु विशेषतया फ्लैट सिस्टम भवति, अपार्टमेंट भवति। एकस्मिन् भवने चत्वारः अट्टाः सन्ति इति चिन्तयतु। मम भवने, मम उपरितन अट्टे कः निवसति इति न जानन्ति जनाः। इतोपि कीदृशी दुर्दशा आवश्यकी? अहं स्मरामि, मम बाल्यकाले अस्माकं ग्रामं प्रति यदि कोऽपि अतिथि आगच्छति, कस्य गृहस्य अतिथि इति नास्ति, चिन्तयतु, सः प्रातःकाले आगतवान्, यत्र सः गन्तुम् इच्छति, यद् गृहं गन्तुम् इच्छति, तत्र घण्टाचतुष्टयानन्तरं प्राप्नोति। लघुनगरं गमनार्थं केवलं 5 निमेषाः आवश्यकाः, किन्तु कदा गच्छति सः? घण्टात्रयं, घण्टाचतुष्टयं तस्य आवश्यकं। किमर्थं? मार्गे कोऽपि सतीश महोदय आगच्छतु, चायं पिबतु, तस्य गृहस्य अतिथिः न सः, किन्तु परिचितः अस्ति, मम ग्रामस्य अतिथिः इति कारणेन सः तं चायं पाययति। अग्रे गच्छति सः अल्पाहारं कारयति, पुनः एकः पानीयं ददाति, पुनः तस्य सुखदं पृच्छति, अरे अहं तस्य गृहं गन्तुम् इच्छामि, गच्छतु, एतत् गृहं भवतः गृहं नास्ति वा इति पृच्छति। अहं स्वयं दृष्टवान् अस्मि, कल्पनां न वदामि। तो अद्य मम उपरितनगृहे त्यजतु, प्रतिवेशी गृहे कः अस्ति इत्यपि वयं न जानीमः। प्रतिवेशिनः पुत्रस्य नाम किम्? अस्माकं कल्पना नास्ति। यदि कोऽपि दिवङ्गतः भवति, तर्हि कः दिवङ्गतः, किमर्थं दिवङ्गतः इत्यपि बोधः मानवानां नास्ति इति परिस्थितिः यदि आगता अस्ति, तर्हि विकासेन लाभः कः जातः?
वयम् उत्तमान् मार्गान् निर्मितवन्तः। अस्माकं यानस्य गतिः शततः न्यूना न भवति। शतेन वेगेन एव वयं गच्छन्तः भवामः, किन्तु कति वृक्षाः कर्तिताः? तस्य गणनां कः करोति? भोजनं सर्वत्र उपलभ्यते। अद्यत्वे लघु लघु स्थानेषु अपि होटेल् सन्ति, उपाहारगृहाणि सन्ति, किन्तु अन्नस्य निर्मातारः ये सन्ति कृषिकाः, तेषां विषये के चिन्तयन्ति? जनान् पृच्छतु, तण्डुलः कुत्र लभ्यते? सः वदति माल् मध्ये। तण्डुलः माल् मध्ये उत्पन्नाः भवन्ति वा? तण्डुलाः, गोधूमाः, चणकाः कुत्र उत्पन्नाः भवन्ति? कृषिक्षेत्रे। कृषिक्षेत्रं सर्वं रसायनेन व्याप्तं, सर्वत्र रसायनानि सन्ति। पुष्पाणि सुन्दराणि जातानि, तस्य वर्णः दिनद्वयं न नश्यति, पुष्पं म्लानं न भवति, किन्तु तस्य पुष्पस्य सुगन्धः अस्ति वा? अहं स्मरामि, वयमपि सर्वे अनुभविनः स्मः। पाटलपुष्पं, गुलाब पुष्पं, पाटलपुष्पं, तद् यदि एकं पुष्पं प्रकोष्ठे स्थाप्यते, संपूर्ण प्रकोष्ठे तस्य सुगन्धः भवति स्म। इदानीन्तन नूतनानि पुष्पाणि सुन्दराणि भवन्ति, सुगन्धरहितानि सन्ति, तत्र कोऽपि सुगन्धः नास्ति। प्रगतिः अभवत् वा? अभवत्। लाभः अभवत् वा? न। एतादृशाः बहवः विषयाः सन्ति। वयम् अयोग्यविषयाणां चिन्तनार्थम् इदानीं न उद्युक्ताः, किन्तु बहवः विषयाः ये परिवर्तनरूपेण जाताः, तेषां सर्वेषामपि कृते अस्माभिः महत् मूल्यं दत्तं। मानवीयताविषये, आर्थिकविषये, प्रकृतिविषये, समाजविषये, कुटुम्बविषये। अस्माकं क्षेत्राध्यक्षः उद्घाटनकार्यक्रमे बहून् अंशान् उक्तवान्। मम पुत्रस्य शिक्षणं भवतु, मम पुत्रस्य अधिकम् उत्तमं धनं भवतु, अतः सः पुत्रः विदेशं प्रति प्रेषितः, सः तत्रैव रमते। अत्र का स्थितिः? अत्र तस्य कृते केवलं धनम् आगच्छति। कति रूप्यकाणि? लक्षशः रूप्यकाणि आगच्छन्ति। लक्षशः रूप्यकाणि किं खादनीयानि वा? हास्पिटल् मध्ये नेतुम् एकः जनः आवश्यकः वा न वा? सायङ्काले प्रातःकाले खादनार्थं कोऽपि एकः जनः आवश्यकः वा न वा? परिवेशनार्थं तन्नास्ति। सः तत्र उपविश्य वदति, धनं प्रेषयामि। किं धनेन सर्वं साधितं भवति वा? न भवति। राजस्थाने उदाहरणं वदामि। राजस्थाने तु जलस्य महती समस्या अस्ति। सर्वोपि मरुभूमिप्रदेशः। तत्र जलम् आनेतव्यं चेत् 7 किलोमीटर् 8 किलोमीटर् चलनीयं भवति। अतः यदा गृहिण्यः घटं नयन्ति, ते घटं न नयन्ति, ताः घटान् नयन्ति। एकस्मिन् समये 6-7 घटान् नयन्ति, कारणं वारं वारं गमनं न शक्यते। तादृशपरिस्थितौ अपि यदा कोऽपि अतिथिः आगच्छति, चिन्तयतु, ग्रामं प्रति एकं यानम् आगतं, टेम्पो ट्रावेलर् आगतं, मिनि बस् आगतम् इति चिन्तयतु, तस्य कृते जलम् आवश्यकं। सम्पूर्णग्रामः आगच्छति जलं दातुं, सम्पूर्णग्रामः। सः कोऽपि परिचितः जनः नास्ति, किन्तु जलं धर्मः इति वदति। जलं समाप्तं खलु, किं 7 किलोमीटर् अस्ति, आनयामः, किन्तु तेषां मुखं पश्यतु, कथं तृप्तिः अस्ति तेषां मुखे। एषा अस्माकं परम्परा आसीत्। मानवः मानवं मानवरूपेण पश्यति स्म। इदानीम् एतादृशानि बहूनि परिवर्तनानि यानि समाजे आगतानि, तेन कारणेन भारतं भारतत्वयुक्तं कुत्रचित् नास्ति इति दुःखं भवति। तर्हि किं करणीयं? सामान्यतया समाजे एकं चिन्तनमस्ति, यदि देशस्य परिवर्तनं करणीयमस्ति तर्हि कः करिष्यति? मोदी करिष्यति। कः करिष्यति? ये अस्माकं नेतारः सन्ति, राजनीतिपटवः सन्ति, ते करिष्यन्ति। वयं किं करिष्यामः? वयं निद्रां करिष्यामः, वयं परस्परं कोलाहलं करिष्यामः, वयं धनार्जनं करिष्यामः, वयं केवलं स्वार्थचिन्तनं करिष्यामः। समाजपरिवर्तनं राजनेतारः करिष्यन्ति, मठमन्दिराणि करिष्यन्ति,
आश्रमः करिष्यन्ति, अस्माकं कर्तव्यं तद् न इति एकः विचित्रः भावः समाजे दृश्यते। किन्तु तेन चिन्तनेन प्रयोजनं नास्ति। एतासां समस्यानां निराकरणार्थम् एकमेव उत्तरं, तत् किं? क्रिया एव हि उत्तरम्। एकदा वदामः, सर्वे न उक्तवन्तः, क्रिया एव हि उत्तरम्। तर्हि क्रियां कः करिष्यति? अहम् इति वक्तव्यं। क्रियां कः करिष्यति? तदैव भवति तद्। यदा अहं करोमि तदा अन्ये जनाः कुर्वन्ति। गतसप्ताहे एकं प्रसङ्गं पठितवान्। एकः पितामहः पौत्रं मन्दिरं प्रति आनीतवान्। तस्य पितामहस्य मित्रं तत्र एकः आसीत्। एषः पितामहः पौत्रम् उक्तवान्, हे गत्वा नमस्कारं करोतु। पौत्रः उक्तवान्, अहं न करोमि नमस्कारम् इति उक्त्वा धावितवान्। पितामहः कुपितः अभवत्, किन्तु तस्य दुःखमपि अभवत्। सः मित्रं वदति, पश्यतु, अद्यतनाः बालाः न शृण्वन्ति, ते सर्वेपि अहङ्कारिणः जाताः। पश्यतु, नमस्कारं करोतु इति उक्तवान्, सः न कृतवान्। मित्रं वदति, बालाः उपदेशं न शृण्वन्ति, ते अनुकरणं कुर्वन्ति। भवान् किमपि न करोतु, तं किमपि न वदतु, भवान् स्वयं नमस्कारं करोतु, अग्रिमसप्ताहे मया सह पुनः सम्भाषणं करोतु इति। एषः पितामहः पौत्रं किमपि न उक्तवान्, स्वयं गत्वा नमस्कारं कृतवान्। हस्तद्वयं योजयित्वा नेत्रे निमील्य नमस्कारं कृतवान्, शान्ततया स्थितवान्, अग्रे गतवान्। द्वितीयमन्दिरे नमस्कारं कृतवान्। एवं द्वितीयमन्दिरेषु तेन समानकार्याणि कृतानि। पौत्रः अपि तथैव कृतवान्। अनन्तरं सः वदति, भवान् यद् उक्तवान् सत्यमस्ति भोः, पश्यतु, मम पौत्रः इदानीं नमस्कारं करोति। तदा मित्रम् उक्तवान्, भवतः पौत्रः नमस्कारं न करोति, सः भवतः अनुकरणं करोति। अतः अनुकरणं मानवानां स्वभावः अस्ति। महात्मा गान्धी अस्माभिः सर्वैः श्रुतः। सः साबरमती मध्ये यदा आसीत् तदा सः तस्य या वीथिः आसीत्, लघुमार्गः, तस्याः वीथ्याः निरन्तरं स्वच्छतां करोति स्म। प्रतिदिनम् एकवारं सः स्वच्छतां सर्वं कृतवान्, प्रवासार्थं गतवान्। प्रायः केषाञ्चित् दिनानाम् अनन्तरम् आगतवान्। पश्यति, सम्पूर्णवीथिः मलिना अस्ति। यदा सः अन्तः प्रविष्टवान्, जनाः तमेव वदन्ति, हे गान्धी महोदय, भवान् कुत्र गतवान् आसीत्? वीथिं कः स्वच्छां करिष्यति? भवान् नास्ति, वीथिः अपि स्वच्छा न अभवत्। तस्मिन् दिने महात्मनः गान्धेः बहु दुःखम् अभवत्, बहु खेदम् अनुभूतवान्। सः उक्तवान्, केवलम् अहमेव करोमि, कार्यं न भवति। मया तस्मिन् कार्ये अन्ये जनाः अपि योजनीयाः, तदा परम्परा निर्मिता भविष्यति। अतः विषयद्वयम्, एकं यत्किमपि करणीयं स्वयं करणीयं, तदा अन्ये जनाः अनुकरणं करिष्यन्ति, किन्तु जनाः अपि योजनीयाः। केवलम् अहमेव करोमि इति भवति चेत् परम्पराणां निर्माणं न भवति। यत्र यत्र परम्पराः न सन्ति तत्र तत्र तस्य जनस्य गमनानन्तरं सर्वं समाप्तं भवति इति इतिहासे सर्वत्र अस्ति। गायकानाम् उदाहरणानि स्वीकरोतु। ये गायकाः अन्येषां गायकानां निर्माणं कृतवन्तः, तत्र तत्र तेषां परम्परा रक्षिता अस्ति। सङ्गीतक्षेत्रे घराना इति वदन्ति। ग्वालियर् घराना, जयपुर घराना, भोपाल घराना, इन्दोर् घराना। घराना इत्युक्ते परम्परा इति अर्थः। यदि गायकं पृच्छति, भवान् किं घराना गायकः? सः अभिमानेन वदति, अहं ग्वालियर् घराना गायकः। बहु उत्तमं। भवतः गुरुः कः? तस्य गुरुः कः? तस्य गुरुः कः? सम्पूर्णपरम्परां वदति। अतः एव खलु वदति, अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् इति वदामः वयं। किमर्थं? कारणं तेन परम्परा निर्मिता। ये परम्परां न निर्मान्ति तेषाम् अग्रिमसन्तति, नेक्स्ट जनरेशन मध्ये कोऽपि अनुयायी न भवति। ज्ञानम् आसीत्, ज्ञानं गतम् इति भवति।
अतः द्वितीयः विषयः एषः। एवं सति एतेषां सर्वेषामपि विचित्रकारणानां पृष्ठभूमौ मुख्यः दोषी कः, अपराधी कः? मानवः। कः कः अपराधी कः अस्ति? मानवः। वृक्षाणां छेदनं कः कृतवान्? मानवः। समीचीनं। सर्वत्र प्लास्टिक् प्रसारणं कः कृतवान्? जलं कः दूषितवान्? मानवः। परस्परं वैमनस्यं कलहं कः निर्मितवान्? मानवः एव निर्मितवान्। कुटुम्बं तस्यैव कुटुम्बं, किन्तु स्वस्य अहङ्कारकारणेन अथवा अज्ञानकारणेन कस्यचित् लोभस्य कारणेन कुटुम्बमेव नाशितवान्। कः? मानवः। मम प्रतिष्ठा भवतु इति कारणेन अनावश्यकविषयान् स्वजीवने कः आनीतवान्? मानवः एव आनीतवान्। अतः यदि परिवर्तनं करणीयं, केन करणीयं? मानवेन मया। केन करणीयं? यथा प्रथमं प्रश्नं पृष्टवान्, वयं सर्वे भारतीयाः, तदा द्वितीयः प्रश्नः, वयं सर्वे मानवाः मानवाः? कस्यापि शङ्का अस्ति? अस्ति चेत् पृष्ठतः उपविशतु। पुरतः एव अमानवः चेत् मां ताडयिष्यति इति भवति। तर्हि परिवर्तनं केन करणीयं? मानवेन मया। केन करणीयं? मया। तत् परिवर्तनं कीदृशम् इति विषये एका सर्वत्र चर्चा प्रचलति। तस्य एकः सुन्दरः शब्दः अस्ति, पञ्चपरिवर्तनानि। एकदा उच्चारयन्तु। यदि गूगल मध्ये सर्च कुर्वन्ति सर्वमपि प्राप्यते। वयं विस्तृततया तत् पठामः, अवश्यं पठनीयं। तदा अस्माकं कश्चन बोधः भवति। अत्र तु समयः अल्पः इति कारणेन केवलं तेषाम् अंशानां लघु परिचयं कारयितुं यत्नं करिष्यामि। राष्ट्रस्य चिन्तनं यदस्ति, समग्रदेशस्य अस्माकं पूर्वजः भारतदेशं राष्ट्रपुरुषत्वेन दृष्टवन्तः। किं रूपेण दृष्टवन्तः? राष्ट्रपुरुषत्वेन। एकस्य शरीरस्य यदि वर्धनं भवेत्, विकासः भवेत्, वर्धनं विकासः तयोः भेदः अस्ति। वर्धनं नाम केवलं भौतिकं वर्धनं, किन्तु विकासः नाम आन्तरिकं वर्धनं। यदि कोऽपि वदति मम हस्तः वर्धितः, तर्हि वर्धनं योग्यं वा विकासः योग्यः वा? यदा पादयोः वर्धनं भवति, गजपादः भवति, हस्तिपादः इति वदन्ति आयुर्वेदक्षेत्रे, सः वर्धनस्य उदाहरणरूपः। तद् योग्यं वा अयोग्यम्? अयोग्यं खलु। सः रोगः अस्ति। न न, मम कर्णस्य वर्धनं भवतु, एतावान् कर्णः यदा गजस्य भवति तथा। प्रयोजनमस्ति वा? मम हस्तस्य वर्धनं भवतु वा विकासः भवतु? विकासः। तत्र बलम् आगच्छेत्, सौन्दर्यम् आगच्छेत्, मसल्स् आगच्छेत्, तदा तस्य किं भवति? वर्धनं न भवति, विकासः भवति। बुद्धेः मस्तिष्कस्य वर्धनम् अपेक्षितं वा विकासः अपेक्षितः? विकासः अपेक्षितः। तो वर्धनं भिन्नं, विकासः। राष्ट्रपुरुषस्य वर्धनं न अपेक्षितं, विकासः अपेक्षितः। किन्तु कीदृशः? समानरूपेण सर्वेषाम् अङ्गानाम् अपेक्षितः। केवल तन्त्रज्ञानस्य विकासः भवति, परम्पराणां विकासः न भवति, प्रयोजनं नास्ति। सर्वमपि समानरूपेण वर्धितं भवतु इति धिया पञ्चस्थानेषु परिवर्तनं करणीयम् इति राष्ट्रपुरुषचिन्तकैः एते बिन्दवः स्थापिताः सन्ति। तत्र प्रथमसत्रे सूचना आसीत्, सर्वेषां कृते टिप्पणीपुस्तिका दत्ता अस्ति, लेखनी दत्ता अस्ति, तयोः द्वयोः अपि किञ्चित् उपयोगः करणीयः। चित्रलेखनार्थं न, यदत्र उच्यते तस्य लेखनार्थं लिखामः, तदा स्मरणे भवति। तत्र प्रथमः विषयः चिन्त्यते सामरस्यम्। एकदा उच्चारयन्तु। सामरस्यं। केषु सामरस्यं? मानवेषु, अस्मासु एव। लघु एकं प्रसङ्गं वदामि, किञ्चित् अनुभवं प्राप्नुमः चेत् भवति। एकः जनः, तस्य अन्तरङ्गेपि भक्तिः अस्ति, सोऽपि श्रीकृष्णम् अत्यन्तं भक्त्या पश्यति। तस्य जीवनं कृष्णमयमस्ति, किन्तु यदा सः कृष्णस्य मन्दिरम् आगच्छति, जनाः तं वदति, हे गच्छतु गच्छतु, दर्शनं न करोतु,
किमर्थं? कारणं भवान् समाजे एक विशिष्टजातीयः जनः अस्ति, भवान् निम्नजातीयः अस्ति, भवान् अयोग्यः अस्ति। एकक्षणं विचारं करोतु, तस्य जनस्य स्थाने आत्मानं स्थापयतु, सोढुं शक्यते वा? एकः प्रसङ्गः घटितः, तं प्रसङ्गं वदामि। संस्कृतभारत्याः ज्येष्ठः कार्यकर्ता यदा सः पूर्णकालिकरूपेण आसीत्, एकं गृहं गतवान्। परिचयः नास्ति तस्य कृते भोजनं दातव्यं। कुत्र दत्तं भोजनं? यत्र पादरक्षाः स्थाप्यन्ते खलु, गृहस्य अन्तिमस्थलं, तत्रैव भोजनं दत्तवन्तः। पार्श्वे पादरक्षाः सन्ति, एषः तत्र भोजनं कुर्वन् अस्ति। किमर्थं? सः किं जातीयः इति वयं न जानीमः, अतः गृहे तस्य प्रवेशः मास्तु। यदा सः द्वितीयदिने स्नानं कुर्वन् आसीत्, स्नानकरणसमये तस्य शरीरं दृष्टं, तस्य शरीरे कानिचित् चिह्नानि दृष्टानि। ओहो, एषः अस्मज्जातीयः। अतः द्वितीयदिने तस्य भोजनं पाकशालायाम् अभवत्। परिवर्तनं कुत्र अभवत् वदतु? सः जनः परिवर्तितः वा? न। गृहजनः परिवर्तितः वा? न। कुत्र परिवर्तनं जातं? केवलं चिन्तने परिवर्तनं जातम्। एकः जनः यः पादरक्षा समीपे उपविष्टवान् आसीत्, सः पाकगृहम् आगतवान्। समाजे एतादृशाः जनाः सन्ति, ये इदानीमपि दूरे स्थापिताः, तेपि मानवाः, तेषां शरीरे अपि ए बी ओ एतेव रक्तगणाः सन्ति। तेपि समाजतः एव ऑक्सीजन स्वीकुर्वन्ति, तेपि अन्नमेव खादन्ति, तेपि भक्तिभावयुक्ताः सन्ति, तेषामपि डीएनए मध्ये एटीसीजी इत्येव सन्ति, तेषामपि आरएनए तथैव अस्ति, तेषामपि भारतीयता अस्ति, तेषां रक्तमपि रक्तवर्णीयमेव अस्ति। ते सर्वेपि अस्मत्समानाः एव, किन्तु यथा काश्चन कुप्रथाः समाजे आगताः, तेषां कारणेन तेषां दूरे स्थापनम् अभवत्। कैः कृतं? मानवैरेव कृतं। विचारं करोतु, अस्माकम् एतत् शरीरमस्ति, अहम् एतं हस्तं पार्श्वे स्थापयामि, मम एषः हस्तः नापेक्षितः, एषः किञ्चित् कृष्णवर्णीयः अस्ति, एषः किञ्चित् भिन्नजातीयः अस्ति, तर्हि मम शरीरं पूर्णं भवति वा? जनाः मां पूर्णं पुरुषं चिन्तयिष्यन्ति वा? किं वदिष्यन्ति? एषः हस्तरहितः अस्ति, एषः पादरहितः अस्ति, एषः खञ्जः अस्ति, एषः कुब्जः अस्ति, एषः अन्धः अस्ति, एषः बधिरः अस्ति इति खलु वदिष्यति। अस्माकं राष्ट्रपुरुषः तादृशः अस्ति इदानीं। कारणं वयम् एकं समाजं पार्श्वे स्थापितवन्तः। तस्य स्कन्धे हस्तं स्थापयतु, तं मन्दिरम् आनयतु, तस्य कृते प्रसादं ददातु, तस्य अश्रूणि यदा आगच्छन्ति खलु, आनन्दाश्रूणि, पर्याप्तम्, अस्माकं सर्वेषां जीवनं पावनं भविष्यति। कुम्भपर्वणि तद् चित्रं द्रष्टुं शक्यते। कोऽपि अहम् एषः मदीयः एषः अपरः इति भावः एव नास्ति, सर्वे समानः। तस्य आवश्यकता अस्ति, कारणम् एषः यः भेदभावः अस्ति, एषः भेदभावः वैज्ञानिकः अपि नास्ति, धार्मिकः अपि नास्ति, शास्त्रीयः अपि नास्ति। कोऽपि कस्मिन्नपि ग्रन्थे दर्शयतु एतादृशः भेदभावः साइंटिफिक अस्ति, वैज्ञानिकः अस्ति। कोऽपि वदेत् एतत् सर्वम् अस्माकं विज्ञानेन उक्तमस्ति, नास्ति। It is not scientific, it is not also cultural, it is not also शास्त्रीयः, तत्र कुत्रापि शास्त्रीयत्वं नास्ति। अरे यस्य वैज्ञानिकी पृष्ठभूमिः एव नास्ति, तस्य किमर्थं पालनं करणीयं जीवने? त्यजतु। अयं निजः परो वेति गणना लघुचेतसाम् इति अस्माकमेव खलु परम्परा अस्ति, तत् स्वजीवने आनयतु। कस्य जीवने? मम जीवने इति आरम्भः करणीयः। कोऽपि भेदः नास्ति, सर्वेपि अस्मदीयाः इति भावः अस्माकं पूर्वजाः तदेव प्रकटितवन्तः। हिन्दवः सोदराः सर्वे न हिन्दू पतितो भवेत्, मम दीक्षा हिंदू रक्षा मम मंत्र समानता इति अस्माकं पूर्वजैव दत्तः मंत्रः। एकवारं मंत्रं वदामः। हिन्दवः सोदराः सर्वे न हिंदू पतितो भवेत्, मम दीक्षा हिंदू रक्षा मम मंत्र समानता। अतः कोऽपि उच्चः नास्ति, कोऽपि नीचः नास्ति, सर्वेपि वयं भारतमातुः पुत्राः। अतः अहं
सर्वान् एकत्र मेलयित्वा नयामि इति सामाजिकसमरसता विषये अस्माभिः चिन्तनं करणीयं स्वस्य जीवने तत्सर्वम् आनेतव्यं सर्वैः सह समानव्यवहारः करणीयः द्वितीयः विषयः अस्ति पर्यावरणरक्षणम् अथवा प्रकृतिरक्षणं यथा कथमपि वयं लिखामः लिखन्तः स्मः खलु पर्यावरणरक्षणम् इत्यस्य कः अर्थः बहवः अंशाः सन्ति तत्र स्थूलतया त्रयः अंशाः जलरक्षणं वनरक्षणम् अवकरात् रक्षणम् जलरक्षणम् इत्यस्य कः अर्थः द्विविधः जलस्य रक्षणमपि करणीयं जलस्य संरक्षणमपि करणीयम् उदाहरणार्थं वयं यानस्य क्षालनं कुर्मः कथं कुर्मः नलिकां स्थापयामः जलं चलति कति लीटर् जलं गतं वयं न जानीमः क्षालनीयं किम् आसीत् लघुयानम् एकं स्कूटर् यानं वस्तुतः अर्धद्रोणी जलेन पर्याप्तं भवति शॉवर् अस्ति अस्माकं गृहे सुखं भवति वयं सर्वे उष्णप्रदेशीयाः एकवारं शॉवर् चालितं कति लीटर् जलम् आपतति वयं न जानीमः तत् जलं गतं पुनः कस्यापि उपयोगाय नास्ति तत् पानजलं गतमेव तत् एवं जलस्य रक्षणं करणीयम् अनन्तरं तत् दूषितं न भवेत् इत्यपि चिन्तनं करणीयम् अपरम् उदाहरणं चिन्तयतु वाशिङ्ग् मशीन् अस्ति मम श्रमः भवति अथवा अहम् आधुनिकः अस्मि अतः वाशिङ्ग् मशीन् मध्ये उपयोगं करोमि वस्त्रक्षालनं करोमि कति वस्त्राणि क्षालनीयानि 3 अथवा 4 वाशिङ्ग् मशीन् मध्ये स्थापितानि जलं कियत् गच्छति 50 लीटर् जलं गच्छति 4 वस्त्राणां क्षालनार्थं कियत् जलम् आवश्यकं 10 लीटर् अपि न आवश्यकं गतं तत् जलम् एवं जलविषये बहवः अंशाः वक्तुं शक्याः वृक्षस्य रक्षणस्य विषये सर्वदापि हास्यास्पदं जनाः वदन्ति किं प्रतिवर्षं यत्र भवति तत्रैव वृक्षारोपणकार्यक्रमः लज्जा नास्ति प्रतिवर्षं यत्र भवति इत्यस्य कः अर्थः गतवर्षेपि तदा वृक्षारोपणं कृतं ते वृक्षाः कुत्र सन्ति मृताः तर्हि किमर्थं वृक्षारोपणं कृतवान् वृक्षाः चित्रीकरणार्थं न सेल्फी निमित्तं वृक्षारोपणं न करणीयं तेषां रक्षणार्थं वृक्षारोपणं करणीयं ते च वृक्षाः कीदृशाः भारतीयाः वृक्षाः वैदेशिकः वृक्षाः न किमर्थं कारणं भारतीयाः वृक्षाः भारतीयवातावरणं पोषयन्ति ते एव ऑक्सिजन् यच्छन्ति भारतीयवृक्षाणाम् उपरि एव पक्षिणः नीडनिर्माणं कुर्वन्ति वैदेशिकवृक्षेषु भारतीयपक्षिणः नीडनिर्माणं न कुर्वन्ति भारतीयवृक्षाः फलं यच्छन्ति पुष्पं यच्छन्ति काष्ठं यच्छन्ति छायां यच्छन्ति वैदेशिकवृक्षाः एतेषु एकमपि न यच्छति इति कारणेन वैदेशिकवृक्षाः न रक्षणीयाः स्वगृहे लघु गार्डन् करोतु लघु वृक्षाः स्थापनीयाः तदपि वृक्षसंरक्षणमस्ति तेनापि प्रकृतेः रक्षणं भवति विद्युत् उपयोगः अधिकः उपयोगः कृतः चेत् किं भवति ग्लोबल वार्मिंग इति वदति वैश्विक उष्णीकरणं वस्तुतः वार्निंग एव तत् अतः यत्र यत्र आवश्यकं नास्ति तत्र तत्र दीपस्य निर्वापणं करोतु व्यजनं स्थगयतु केवलं गृहे न सार्वजनिकस्थाने अपि रेलयाने गमनसमये अपि आवश्यकता नास्ति व्यजनं स्थगयतु तेन ग्लोबल वार्मिंग न्यूनं भविष्यति प्रकृतिरक्षणं भविष्यति एवं प्रकृतिरक्षणविषये बहवः अंशाः सन्ति समयाभावात् अहं तु कांश्चन एव स्पृशामि अग्रे गन्तुम् इच्छामि तृतीयांशः अवकरप्रबन्धनम् इत्यस्य कः अर्थः अनावश्यक अवकरं वयं कुर्वन्तः स्मः वक्तव्यं योग्यं भवति वा न वा न जानामि किन्तु तथापि वदामि कश्चन बोधः भवतु इति कारणेन अत्र वयं भोजनं कुर्वन्तः स्मः प्रति व्यक्ति एकः प्लास्टिक् चषकः उपयुज्यमानः अस्ति 150 जनाः दिने कति चषकाणां नाशं कुर्वन्तः स्मः तावन्तः चषकाः अवकरकण्डोलं गच्छन्ति तावन्तः चषकाः प्रकृतिं गच्छन्ति तत्सर्वं प्रकृतिनाशकमेव खलु ततः माइक्रोप्लास्टिक् पुनः अस्माकम् उदरं गच्छन्ति कैन्सर् भवति पापं केन कृतम् अत्र पृष्ठतः अस्ति फलकं केन निर्मितं
प्लास्टिक् द्वारा निर्मितं पात्राणि भोजनपात्राणि सन्ति न न तद् वस्त्रस्यैव क्षम्यतां कागदस्यैव अस्ति इति वदामः तस्य उपरि प्लास्टिक् अस्ति वा नास्ति वा एवं बहवः विषयाः अहं दोषदर्शनार्थं न वदामि किन्तु एतत् सर्वं परिहर्तुं शक्यते एतावान् महान् कुम्भमेलः तत्र प्रचलति 60 कोटिजनाः आगच्छन्ति इति अस्ति 60 कोटिजनाः आगत्य गताः तेषां सर्वेषां कृते वयमेव अभियानं चालितवन्तः एक थाली एक झोला सर्वत्र अभियानं चलितं किमर्थं प्लास्टिक् रहित मेला निर्माणार्थमेव तद् अस्माभिः कृतं स्वस्थाने अपि वयं कर्तुं शक्नुमः इति तस्य स्मरणार्थम् उक्तवान् इति द्वितीयः विषयः पर्यावरणरक्षणम् अथवा प्रकृतिरक्षणं तृतीयः विषयः अस्ति स्वभावजागरणं लिखामः स्व अथवा स्वत्वस्य भावजागरणं तो वयं सर्वे वदामः वयं स्वतन्त्राः स्वतन्त्राः स्मः वा सत्यं कीदृशं स्वातन्त्र्यम् अस्ति अस्माकं भाषा स्वकीया भाषा अस्ति वा तेलुगु भाषया अपि सम्भाषणं कुर्मः चेत् तेलुगु भाषया वदामः वा टैम् इति शब्दः अस्ति वा नास्ति जीवने किमर्थं समयः इति किमर्थं नास्ति स्कूल अस्ति कॉलेज माइक रोड बाइक डेथ एनिवर्सरी एग्जाम रिजल्ट न्यूज़पेपर इलेक्शन टीवी मोबाइल एते सर्वे किं स्वभाषा शब्दाः सन्ति वा विनोदेन अहं वदामि सर्वदा हिंदी भाषायां किंचन वाक्यं हमारे कॉलेज के प्रिंसिपल ने संडे के इवनिंग को सर्टिफिकेट डिस्ट्रीब्यूशन का प्रोग्राम ऑर्गेनाइज किया है उसके बाद डिनर भी होगा आप सभी को इनविटेशन देने के लिए ये कार्ड दे रहा हूं ऐसा क्या भाषा स्वभाषा अस्ति वा नास्ति वेषः स्ववेषः अस्ति किं स्ववेषः नास्ति स्वभाषा नास्ति स्वभोजनं कुत्र अस्ति वयं पिज़्ज़ा खादामः वा न वा पिज़्ज़ा तु त्यजतु केषां खाद्यमिति न वदामि न तु दुःखं भविष्यति कोल्ड् ड्रिङ्क् पिबामः तद् अस्माकम् अस्ति वा अस्माकम् आरोग्यस्य कृते अस्ति वा नास्ति गीतं गायामः किं गीतं डीजे मध्ये यत् गीतं भवति डाम् डूम् डाम् डूम् अस्माकं सङ्गीतमेव न तद् अस्माकं सङ्गीतं मनः प्रेरयति पाश्चात्य संगीतं शरीरं प्रेरयति यदा भारतीय संगीतं शृणुमः आह इति शब्दः आगच्छति यदा पाश्चात्य संगीतं शृणुमः तदा शरीरं चलति यस्य कारणेन शरीरं चलति तद् अस्माकं न यस्य कारणेन मनः प्रसन्नं भवति तद् अस्माकं तदपि अस्माकं जीवने नास्ति अतः स्वदेशीय जीवन रचना निमित्तं 6 सूत्राणि सन्ति एकदा लिखामः वदामि स्वभाषा एकदा वदामः स्वभूषा स्वाभूषण स्वभूषा स्वभोजनं स्वभजनं स्वभवनं स्वभ्रमणम् इति 6 भकाराः सन्ति भाषा भूषा भोजनं भजनं भवनं भ्रमणं स्वल्पेन वदामि स्वभोजनं तु स्पष्टमस्ति यद् आन्ध्रप्रदेशीयं भोजनं तद् अस्माकं भोजनं वयम् अत्र पराठां खादामः पराठा अस्माकं भोजनं न तत् तत्रत्यस्य उष्ण शीतलजनानां भोजनं वयं सर्वत्र सर्वं खादामः इति कारणेन सर्वेषां सर्वे समानरोगाः सन्ति अस्माकं परिसरे यद्यद् अपेक्षितं तदेव अस्माकं पूर्वजैः खादितम् अस्ति खाद्यमानम् अस्ति अत्र वयम् अन्नं खादामः अत्यन्तं तीक्ष्णं कटु खादामः किमर्थम् उष्णप्रदेशः अस्ति आवश्यकं शरीरस्य कृते तत् किन्तु एतदेव अत्यन्तं कटु स्वीकृत्य अहं हिमाचलं गच्छामि न अहम् आन्ध्रप्रदेशीयः मम कृते तत् पचडी आवश्यकमेव निश्चयेन भवता अल्सर् भविष्यति कारणं तस्मिन् प्रदेशे स्वभोजनं तत्रत्य भोजनमेव विषयः अवगतः अतः अग्रे अधिकं विस्तारं न करोमि भ्रमणं कोऽपि विरोधं न करोति अवश्यं गच्छतु सिंगापुरं गच्छतु स्विट्जर्लैंड गच्छतु सर्वत्र गच्छतु
मनसि एकं पृच्छतु, अहं भारतीयः, अहं भारतीयस्थानानि दृष्टवान् वा? भारतीयस्थानानि तीर्थस्थानानि केवलं न सन्ति, वैज्ञानिकस्थानानि, प्रेरणास्थानानि, भक्तिस्थानानि, परम्परास्थानानि, पूजनीयस्थानानि, अनुकरणस्थानानि, अत्यन्तम् उत्तमानि स्थानानि, यस्य दर्शनेन अस्माकं मनसि पूज्यभावः भवति। स्विट्जर्लैंड गच्छति चेत् पूज्यभावः न भवति, विरुद्धभावः भवति। पश्यतु स्विट्जर्लैंड कथं स्वच्छमस्ति, भारतम् अस्वच्छमस्ति। कः कृतवान्? अहमेव कृतवान्। स्विट्जर्लैंड मध्ये वयं तत्र चॉकलेट रैपर न स्थापयामः, भारत आगमनानन्तरम् आदौ एकं चॉकलेट खादित्वा एयरपोर्ट मध्ये स्थापयामः। किमर्थं? भारतदेशः। अरे चॉकलेट रैपर तदेव, मानवः सः एव, भूमि परिवर्तिता, अस्माकं जीवनं परिवर्तितम्। अतः भ्रमणमपि स्वकीयं, भजनम् अस्माकं, भजनं नाम गीतं, सङ्गीतं। अद्य यथा महोदयः गापितवान्, कथम् आनन्दः आसीत्, अहं तदा पश्यन् आसम्, जनाः एवं कुर्वन्तः आसन् आनन्देन, वेङ्कटेश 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 पाहि मां। किम् अभवत्? मनः प्रसन्नम् अभवत्। भारतीयं भजनम्। एवं भाषा भूषा भवनम्, अस्माकं भवनम् अस्ति, भारतीयानां भवनं, किन्तु कार्पेट् मध्ये किं लिखितं भवति? वेल्कम्। किमर्थं? स्वागतं किमर्थं नास्ति? अस्माकं गृहे चित्रं यदस्ति, महाभारतस्य रामस्य रामायणस्य हनुमतः, तद् न, कस्य चित्रं? होम स्वीट होम इति चित्रमस्ति। तत्र प्राणिनः पक्षिणः अस्माकं न, काङ्गारू भवति। कदा दृष्टवान् काङ्गारू? अस्माकं प्राणिवासः न। अहम् ऑस्ट्रेलियातः आनीतवान्। अरे उष्णं स्थापयतु, यद्यपि सः सुन्दरः न, किन्तु अस्माकम् अस्ति गृहे। भारतीयः शुनकः न, अल्सेशन्। वैदेशिकः शुनकः पाल्यते। किमर्थं? प्रेस्टीज् इति वदामः। तर्हि तद् अस्माकं गृहं भवति वा? सः यः वैदेशिकः शुनकः अस्ति, सः तेलुगुभाषां नावगच्छति। अतः तेन सह इंग्लिश मध्ये सम्भाषणं करणीयं। कः मूर्खः बोधितवान् न जानामि। सीट्, किमर्थं सीट्? अरे उपविश्य इति वदतु। सः शृणोति, कारणं सः भवतः भाषां न अवगच्छति, सः हस्तम् अवगच्छति। एतद् अवगत्य यदा वदति उपविश्य, तदा उपविशति। उत्तिष्ठ उत्तिष्ठति, सीट्। प्रातःकाले महानगरेषु पश्यामि, जनान् पृच्छामि, भवान् शुनकं भ्रामयति वा, शुनकः भवन्तं भ्रामयति? सः शुनकः महाशुनकः, एषः कृशः जनः, शुनकः एव एतं नयति, यत्र इच्छति तत्र शौचं करोति, एतस्य बुद्धिः अनुसारं न चलति। तर्हि कुत्र अस्ति स्वगृहम्? अस्ति वा? नास्ति। सर्वाणि यन्त्राणि वैदेशिकानि, सर्वमपि वैदेशिकमस्ति, टाइल्स नास्ति, एयर कंडीशन्ड। भारतीय स्थापत्यशास्त्रे एयर कंडीशन नावश्यकं। कृतवन्तः वा वयं? न कृतवन्तः। एतत् सर्वमपि तत्र अन्तर्भवति। भाषा भूषा भोजनं भजनं भवनं भ्रमणम्, एतेषु षट्सु अंशेषु अपि यदि वयं स्वत्वम् आनयामः, भारतीयत्वम् आनयामः, बहु परिवर्तनं भविष्यति। विश्वासं कृत्वा पश्यन्तु। स्वभूषा, अत्र आन्ध्रप्रदेशे अहं दृष्टवान्, बालकानां विद्यालये कोट अस्ति, टाई अस्ति। अत्र बनियन् अपि न आवश्यकं, तावती उष्णता अस्ति। तत्र कोट टाई धरामः चेत् स्किन् रोगाः भविष्यन्ति वा न वा? त्वक् रोगाः भविष्यन्ति वा न वा? न। कान्वेंट् मध्ये पठेत् महोदय, पठित्वा किं करोति? भवन्तं वृद्धाश्रमं स्थापयिष्यति। भारतीयत्वं तस्य जीवने अस्ति वा? न। इदानीं कमपि बालकम्, अत्र उपविष्टान् सर्वान् अपि भवता सर्वान् प्रष्टुमिच्छामि, स्वस्य मोबाइल नंबर मातृभाषया वक्तुं शक्नुवन्ति वा? हस्तमुपरि करोतु, कति जनाः वक्तुं शक्नुवन्ति? संस्कृतेन न वदामि, तदनन्तरं पृच्छामि। मातृभाषया नास्ति। 943 अग्रे न 94 इंग्लिश एव उक्तवान् अहं। 943 अभवत्। तो स्व मोबाइल नंबर अपि न जानाति। वयं कीदृशः भारतीयः? कथं वयं वदामः अहं स्वातन्त्र्यं प्राप्तवान्? कुत्र अस्ति स्वातन्त्र्यं? तो षट्सु भकारेषु यदि वयम् अवधानं कुर्मः तर्हि अस्मासु स्वदेशीयः भावः। वस्तूनि क्रीणीमः, कानि वस्तूनि? वैदेशिकानि वस्तूनि।
यत्र वयं गच्छामः, माल् मध्ये गच्छामः, तथा वस्तूनि आनयामः। अस्माकं कृषकः अत्यन्तं प्रयत्नेन यत् कृषिभूमौ निर्मितवान् तत् न आनयामः। तत्र गत्वा 300 रूप्यकाणि दत्मः, अत्र एतेन सह बार्गेनिङ्ग् कुर्मः, 5 रूप्यकाणि न्यूनानि स्वीकरोतु। अस्ति वा मनसि कोऽपि स्वभावः अस्ति वा? अरे एतस्य कृते 300 ददातु, सः मूर्खः अस्ति, माल् जनः, तं त्यजतु। न, प्रेस्टीज्। एवं स्वभावः न भवति। यावत्पर्यन्तं वयं स्वविषये चिन्तनं न करिष्यामः तावत् देशस्य विकासः न भवति। अन्तिमं विषयद्वयं कुटुम्बप्रबोधनं, यस्मिन् विषये महोदयः आरम्भे उक्तवान्, दोर्वल् प्रभाकर शर्मा महोदयः। कुटुम्बव्यवस्था भारतस्य आत्मभूतं तत्त्वम् आसीत्। सर्वेपि परस्परं स्नेहं कृत्वा, परस्परं वर्धयन्तः, परस्परं सर्वविध कार्याणि कृत्वा जीवन्तः आसन्। तेन कारणेन एका परम्परा आसीत्। कोऽपि अधिकमपि उत्साही न भवति स्म, कोऽपि अधिक दुःखी अपि न भवति स्म। सर्वदापि ज्येष्ठाः पृष्ठे हस्तं स्थापयति, आनन्दः अभवत् हस्तं स्थापयति, कमर्शियल् ब्रेक् पर्याप्तं, बहु अधिक उत्साहः मास्तु, अन्ये इतोपि बहु उत्तमाः जनाः सन्ति, दुःखम् अभवत् चिन्तां न करोतु, अहमस्मि। भावनिक उद्रेकः यः अस्ति सः कुटुम्बजीवने अत्यन्तं नियन्त्रणे भवति स्म। अद्य एका एव पुत्रः अस्ति गृहे, एका एव पुत्री अस्ति, अतः तस्य भावनिकनियन्त्रणं नास्ति। किमर्थम्? एका एव अस्ति, अतः स यदिच्छति तद् ददातु, यदिच्छति तद् ददातु इति कारणेन तस्य अहङ्कारः भवति, कदापि ब्रेक् नास्ति, तस्य अवरोधः एव नास्ति, सः गत्वा कथं विकासं प्राप्स्यति? कुटुम्बजीवने स्वार्थः इति तत्त्वमेव न भवति। यदा कदापि किमपि अस्माकं परम्परायाम् आसीत् वा न वा, एकं फलम् आगतं, कोऽपि गत्वा खादति वा एकाकी? न। कति जनाः सन्ति? 1 2 3 6 जनाः, तस्य 6 खण्डाः भवन्ति, 6 जनेभ्यः एकैक खण्डं दत्वा एव खादति। एषा कुटुम्बपरम्परा अस्माकम् आसीत्। इदानीम् एक एव पुत्रः, अतः पुत्रस्य कृते एकं फलं, मातुः कृते एकं फलं, पितुः कृते, संविभज्य खादनं नास्ति एव। अतः जनाः किं चिन्तयति, सः बालः किं चिन्तयति, यद्यद् मम कृते आगतं तत् केवलं मम, अन्यस्य तत्र सम्बन्धः नास्ति, मम पितुः अपि सम्बन्धः नास्ति, अग्रे मम पुत्रस्य अपि सम्बन्धः नास्ति, कुटुम्बव्यवस्था समाप्ता। तेन कारणेन महती हानिः अभवत्। अतः कुटुम्बव्यवस्था पुनरुज्जीवनीया, तत्रत्य तत्त्वानि अस्माभिः अवगन्तव्यानि, अस्माकं कुटुम्बे आरम्भः करणीयः। उदाहरणार्थं भोजनं मिलित्वा, एकाकी भोजनं कोऽपि न कुर्यात्। कुटुम्बे यावन्तः जनाः सन्ति सर्वे मिलित्वा एकत्र भोजनं कुर्युः, तेन परिवारभावना। बहवः विषयाः सन्ति, अत्र उपसंहरामि। अन्तिमः विषयः अस्ति नागरिककर्तव्यं। लिखन्तु अथवा एकदा उच्चारयन्तु, नागरिककर्तव्यं। तन्नाम किम्? अस्माकं सर्वेषां कर्तव्यं तद्। उदाहरणार्थं वक्तव्यं चेत्, मार्गेण गच्छन्तः स्मः, सिग्नल् आगतं, केचन इदानीमेव हसन्तः सन्ति, ते अवगतवन्तः। सिग्नल् रक्तवर्णीयम् अस्ति, किं करणीयं? स्थातव्यं वा न वा? न, वयं किं कुर्मः? कोऽपि नास्ति इति मत्वा गच्छामः। सिग्नल् अस्माकं कृते अस्ति, आरक्षकाणां कृते न। हेल्मेट् धरणीयम् इति अस्ति, शिरस्त्राणं धरणीयम्, एषः नियमः अस्ति वा नास्ति? हेल्मेट् किमर्थं न धरणीयं, न धृतवान्, अत्र कोऽपि न पश्यति इति उत्तरम् आगच्छति। भवतः शिरः तु भवतः रक्षणीयं, नियमः अस्ति, अतः पालनीयः नियमः, वयं नियमान् न पालयामः, अतः समस्या अस्ति। रेलयाने, बस् याने कुत्रापि प्रवासं करोतु, उच्चैः जनाः गीतं शृण्वन्तः भवन्ति, तद् न करणीयं। कारणं किम्? अहं श्रोतुम् इच्छामि, किन्तु मम कारणेन समीपे विद्यमानानां सर्वेषां कष्टं भवति, तद् मया चिन्तनीयं वा न वा? तद् मम नागरिकं कर्तव्यमस्ति। याने कोऽपि ज्येष्ठः आगतवान्, मया तस्य कृते स्थानं दातव्यम्, उपविशतु इति वक्तव्यं। कस्यापि कापि आवश्यकता अस्ति, मया पूरणीया, कस्यचित् कृते किमपि वस्तु अपेक्षितम्, अहं नीत्वा ददामि। एते सर्वेपि अंशाः नागरिककर्तव्येषु अन्तर्भवन्ति। यदि वयम् एतानि लघूनि कर्तव्यानि न पश्यामः, वयम् उत्तमः नागरिकः न भवामः,
तर्हि समाजः परिवर्तितः न भविष्यति। अतः नागरिककर्तव्येषु लघुषु अंशेषु नियमपालनं, यः कोऽपि नियमः भवतु, ट्याक्स् दातव्यं, करः दातव्यः, आं ददामि, मम कस्यापि विषयस्य अवधिः समाप्तः, लैसेन्स् इति भवतु, तर्हि किं करणीयं? चिन्ता नास्ति, षण्मासानन्तरं करोमि, न अद्यैव करोतु। यस्य नियमस्य पालनेन मम देशस्य विकासः भविष्यति, सः सर्वोऽपि नियमः पालनीयः। एवं एतानि पञ्चपरिवर्तनानि अस्माकं सर्वेषाम् अनुभवेन, अस्माकं सर्वेषाम् आचरणेन अन्येषां सन्ततीनां कृते अपि उपलब्धानि भविष्यन्ति इति अस्माकं विश्वासः। तेषाम् एकदा उच्चारणं कुर्मः। सामरस्यम् उच्चारयामः। पर्यावरणसंरक्षणं, स्वभावजागरणं, कुटुम्बप्रबोधनं, नागरिककर्तव्यम्। एवं पञ्चपरिवर्तनानि वयम् अस्माकं जीवने आनयामः। केषां जीवने? नाम मम जीवने आदौ एकैकः अपि स्वस्वजीवने आनयेत्, तदा कुटुम्बे आगच्छेत्, तदा अस्माकं परिवारे आगच्छेत्, तदा समाजे, तदा जनपदे, तदा प्रान्ते, तदा राष्ट्रे, तदा सर्वमानवजात्यां, तदा वयम् आनन्देन वक्तुं शक्नुमः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। धन्यवादः।